ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಧನುರ್ಮಾಸದ ಷಷ್ಠಿಯ ಈ ಪಾವನ ದಿನ ನಾವು ಧನುರ್ಮಾಸಕ್ಕೆ ಸಂಬಂಧಿಸಿದ ಒಂದು ಕತೆ ಹಾಗೂ ಷಷ್ಠಿಗೆ ಸಂಬಂಧಿಸಿದ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಪಾಪಗಳು ಭಸ್ಮವಾಗಿ ಹೋಗ್ತವೆ ನಾಗದೋಷ ಕಾಳಸರ್ಪದೋಷ ನವಗ್ರಹ ದೋಷ ಹಾಗೂ ರಾಹುಕೇತು ದೋಷದಿಂದ ಶೀಘ್ರದಲ್ಲಿ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ದರಿದ್ರತೆ ದೂರವಾಗ್ತದೆ ಮತ್ತು ಸಕಲ ಕಷ್ಟಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಜೊತೆಗೆ ಮನಸ್ಸಿಗೆ ಶಕ್ತಿ ಕೂಡ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಧನುರ್ಮಾಸ ಭಕ್ತಿ ಮಾಡಲಿಕ್ಕೆ ಅತ್ಯುತ್ತಮ ಮಾಸ ಧನುರ್ಮಾಸದ ಕಥೆಯನ್ನು ವಿಡಿಯೋದ ಕೊನೆಯಲ್ಲಿ ಹೇಳ್ತೇನೆ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಜೊತೆ ಶಿವದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ಬನ್ನಿ ಹಾಗೂ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರಿಗೆ ಸಂಪಿಗೆಯ ಹೂವನ್ನು ಅರ್ಪಿಸಿ ಸಂಪಿಗೆ ಹೂವು ಸಿಗದಿದ್ದರೆ ಯಾವುದಾದರೂ ಸುಗಂಧಭರಿತ ಹೂವನ್ನು ಅರ್ಪಿಸಿ ಮತ್ತು ದೇವರ ಫೋಟೋಗೆ ಹಾಗೂ ದೇವರ ಕೈಯಲ್ಲಿರುವ ವೇಲಾಯುಧಕ್ಕೆ ಅರಶಿನವನ್ನು ಹಚ್ಚಿ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಗರುಡದೇವರ ತಾಯಿಯ ಹೆಸರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ದೇವಿ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸೋಮಸುಂದರ ಓಂ ಗಣೇಶಾಯ ನಮಃ ಸೋಮಸುಂದರ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ನಿಲ್ಲಿಸಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಧನುರ್ಮಾಸ ಯಾವ ಮಾಸದಲ್ಲಿ ಶುರುವಾಗುತ್ತದೆ ಎ ಆಷಾಢ ಮಾಸದಲ್ಲಿ ಬಿ ಮಾರ್ಗಶೀರ್ಷ ಮಾಸದಲ್ಲಿ ಸಿ ಚೈತ್ರ ಮಾಸದಲ್ಲಿ ಡಿ ವೈಶಾಖ ಮಾಸದಲ್ಲಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಡಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ನೂರ ಎಂಟು ಬಾರಿ ಈ ಶಕ್ತಿಶಾಲಿ ಧನುರ್ಮಾಸ ಷಷ್ಠಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಷಣ್ಮುಖಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನೆಲ್ಗೆ ಹೊಸೊಬ್ಬರಾಗಿದ್ರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಕ್ಲಿಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಮಯೂರೂಷಿತ ಗುಹ ಷೋಡಶ ಭೇದುಖ ವಿಭಾವಯೇತ್ ಮಯೂರೇ ಚ ಸಮಸೀನ ಸರ್ವಾಭರಣಭೂಷಿತ गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितम् गुहषोडशभेदानां षण्मुखं च विभावयेत् मयूरे च समासीनं सर्वाभरणभूषितं गुहषोडशभेदानां षण्मुखं च विभावये मयूरे च समासीनं सर्वाभरणभूषितम् ಈಗ ಧನುರ್ಮಾಸದ ಕಥೆಯನ್ನು ತಿಳ್ಕೊಳ್ವಾ ಒಮ್ಮೆ ಭೂದೇವಿ ವಿಷ್ಣುದೇವರ ಬಳಿ ನಿಮ್ಮನ್ನು ಪ್ರಸನ್ನಗೊಳಿಸುವುದು ಹೇಗೆ ಅಂತ ಕೇಳಿದ್ರು ಆಗ ಶ್ರೀ ವಿಷ್ಣುದೇವರು ನನ್ನ ಪೂಜೆ ಮಾಡಿ ನನ್ನ ಮಂತ್ರ ಸ್ತೋತ್ರಗಳನ್ನು ಹೇಳಿದ್ರೆ ನಾನು ಪ್ರಸನ್ನನಾಗ್ತೇನೆ ಅಂತ ಹೇಳಿದ್ರು ಇದನ್ನು ಕೇಳಿದ ನಂತರ ಭೂದೇವಿ ಗೋದಾದೇವಿಯ ಅವತಾರ ತಗೊಂಡು ಮೂವತ್ತು ದಿನಗಳ ಕಾಲ ಶ್ರೀ ವಿಷ್ಣುದೇವರ ಆರಾಧನೆಯನ್ನು ಮಾಡಿದ್ರು ಗೋದಾದೇವಿಯ ಭಕ್ತಿಗೆ ಮೆಚ್ಚಿ ಶ್ರೀ ವಿಷ್ಣುದೇವರು ಗೋದಾದೇವಿಯನ್ನು ಮದುವೆಯಾದರು ಈ ಮೂವತ್ತು ದಿನಗಳ ಕಾಲವನ್ನೇ ಧನುರ್ಮಾಸ ಅಂತ ಕರೀತಾರೆ ಹಾಗಾಗಿಯೇ ಧನುರ್ಮಾಸದಲ್ಲಿ ದೇವರ ಆರಾಧನೆಗೆ ವಿಶೇಷ ಮಹತ್ವವನ್ನು ಕೊಡಲಾಗಿದೆ ಧನ್ಯವಾದಗಳು